श्रीदुर्गायै नमः। श्रीदुर्गा सप्तशती तृतीयोऽध्यायः। ध्यानम्। ॐ उद्याद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानिश्चिक्षुरः कोपात् ययोद्धुमथाम्बिकाम्। स देवीं सरभर्षेण बवर्ष समरेऽसुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं बिभ्याध चैव गात्रेषु छिन्नधन्वा नमासु गयेः सच्छिन्नधनवा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान्। तस्यः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं च कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढश्चामरस्त्रीदशार्दनः सोऽपि शक्तिं ममोचाथ दिव्यस्तामम्बिका द्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभाम्। भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणस्तदपि साक्षिणात् ततः सिंहासमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चस्त्रीदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान् महीं गतौ युयुधातेति संरब्धौ प्रहारैरतुदारुणैः ततो वेगात्कमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्च रणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलश्चैव करालश्च निपातितः। देवी क्रुद्ध्वा गदापातैश्चूर्णयामास चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रस्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं सञ्चीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित् तुण्डप्रहारेण खुरक्षेपस्तथा परान् लाङ्गूलस्ताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः
कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरच्छुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चाश्चिक्षेप च ननाद च वेगभ्रमण भिक्षुण्णा महितस्य व्यसीरयत् लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः धुतशृङ्ग विभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्तः शतशो निपेतुर्नभसो अचलाः इति क्रोधसमाधमात मा पतन्तं महाशुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपासं तं बबन्ध महाशुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत्यस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्ययत् तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरक्रन्तत ततो महाशुरो भूयो माहिषं वपुरस्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूतरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जस्यत्यांशु देवताः ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुपुस्तं सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो न नृत्युश्चाप्सरो गणाः ॐ जय जय श्री मार्कण्डेय महापुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयः सत्याः सन्तु मम कामाः पूर्णाः सन्तु मनोरथाः श्रीजगदम्बार्पणमस्तु।